अद्य वयं डालिया आयुर्वेद महाविद्यालये चिकित्सालये च आगताः स्म। आगच्छतु अस्माभिः सह अस्माकं महाविद्यालयः जानीमः। क्रमशः एकमेकम् आयामः पश्यामः। पश्यतु तत्र उद्यानम् अस्ति। एषः रचनाशास्त्रविभागः। अत्र बहुधानि अस्तीनि सन्ति। पश्यतु। एषः क्रियाशरीरविभागः। अत्र बहूनि साधनानि सन्ति। पश्यन्तु। पश्यन्तु एषः संहितासिद्धान्त एवं संस्कृतविभागः अस्ति। पश्यन्तु तत्र पुस्तकालयः अस्ति। पुस्तकालये बहवः ग्रन्थाः सन्ति। अद्यतनीयसमाचारपत्रमपि अस्ति। पश्यन्तु अत्र सभागृहम् अस्ति। अस्माकं सर्वे कार्यक्रमाः अत्र भवन्ति। अहो भवान् कुत्र गच्छति? अहं परीक्षा दत्त्वा आगच्छामि। पश्यतु सपाद 1:00 अद्य संस्कृतस्य परीक्षा आसीत् भोः। आम् महोदय, भवतः परीक्षा कथं गता? सम्यक् न गता भोः। सम्यक् न गता वा? ओहो, एषः मिथ्या